ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ. ಶನಿವಾರ ಮತ್ತು ಮಂಗಳವಾರದ ದಿನಗಳಂದು ಆಂಜನೇಯ ದೇವರನ್ನು ಆರಾಧಿಸಲಾಗುತ್ತದೆ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀ ಆಂಜನೇಯ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಆಂಜನೇಯ ಭುಜಂಗ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಕಾಲಾಗ್ನಿಯಂತಹ ಕಷ್ಟವೂ ಕೂಡ ಪರಿಹಾರವಾಗುತ್ತದೆ. ಸಂಸಾರದ ಭಾರದಿಂದ ಉತ್ಪನ್ನವಾದ ಕಷ್ಟಗಳು ಕ್ಷಣದಲ್ಲಿ ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ದೇಹದ ಅಂಗಾಂಗಗಳಿಗೆ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ. ಇಂದಿನ ಮನೆ ಮದ್ದು ಹೀಗಿದೆ. ಕೆಲವರಿಗೆ ಸ್ವಲ್ಪ ಧೂಳು ಬಿದ್ದರೂ ಕಣ್ಣು ಕೆಂಪಗಾಗುತ್ತದೆ ಮತ್ತು ಕಣ್ಣು ನೋವಾಗುತ್ತದೆ. ಹೀಗೆ ಆದಾಗ ಸೀಬೆಗಿಡದ ಹೂವಿನ 2 ಹನಿ ರಸಕ್ಕೆ 2 ಹನಿ ರೋಸ್ ವಾಟರ್ ಹಾಕಿ ಆ ರಸದ 2 ಹನಿಯನ್ನು ಕಣ್ಣಿಗೆ ಹಾಕಿ. ಸೀಬೆಗಿಡದ ಹೂವು ಸಿಗದಿದ್ದರೆ ಬರೀ ರೋಸ್ ವಾಟರನ್ನು ಕೂಡ ಬಳಸಬಹುದು. ಇಷ್ಟು ಮಾಡಿದರೂ ಕಣ್ಣು ನೋವು ಹಾಗೂ ಕೆಂಪಗಾಗಿರುವ ಕಣ್ಣು ವಾಸಿಯಾಗದಿದ್ದರೆ ತಕ್ಷಣ ವೈದ್ಯರನ್ನು ಸಂಪರ್ಕಿಸಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಜೈ ಆಂಜನೇಯ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಘನದ್ರತ್ನ ಜಂಭಾರಿದಂಭೋಳಿಭಾರಂ ಘನದಂತ ನಿರ್ಧೂತ ಕಾಲೋಗ್ರದಂತಂ ಪದಾಘಾತ ಭೀತಾಬ್ಧಿಭೂತಾದಿವಾಸಂ ರಣಕ್ಷೋಣಿದಕ್ಷಂ ಭಜೆ ಪಿಂಗಳಾಕ್ಷಂ. ಘನದ್ರತ್ನ ಜಂಭಾರಿದಂಭೋಳಿಭಾರಂ ಘನದಂತ ನಿರ್ಧೂತ ಕಾಲೋಗ್ರದಂತಂ ಪದಾಘಾತ ಭೀತಾಬ್ಧಿಭೂತಾದಿವಾಸಂ ರಣಕ್ಷೋಣಿದಕ್ಷಂ ಭಜೆ ಪಿಂಗಳಾಕ್ಷಂ. ಘನದ್ರತ್ನ ಜಂಭಾರಿದಂಭೋಳಿಭಾರಂ ಘನದಂತ ನಿರ್ಧೂತ ಕಾಲೋಗ್ರದಂತಂ ಪದಾಘಾತ ಭೀತಾಬ್ಧಿಭೂತಾದಿವಾಸಂ ರಣಕ್ಷೋಣಿದಕ್ಷಂ ಭಜೆ ಪಿಂಗಳಾಕ್ಷಂ. ಘನದ್ರತ್ನ ಜಂಭಾರಿದಂಭೋಳಿಭಾರಂ ಘನದಂತ ನಿರ್ಧೂತ ಕಾಲೋಗ್ರದಂತಂ ಪದಾಘಾತ ಭೀತಾಬ್ಧಿಭೂತಾದಿವಾಸಂ ರಣಕ್ಷೋಣಿದಕ್ಷಂ ಭಜೆ ಪಿಂಗಳಾಕ್ಷಂ. ಘನದ್ರತ್ನ ಜಂಭಾರಿದಂಭೋಳಿಭಾರಂ ಘನದಂತ ನಿರ್ಧೂತ ಕಾಲೋಗ್ರದಂತಂ ಪದಾಘಾತ ಭೀತಾಬ್ಧಿಭೂತಾದಿವಾಸಂ ರಣಕ್ಷೋಣಿದಕ್ಷಂ ಭಜೆ ಪಿಂಗಳಾಕ್ಷಂ. ಘನದ್ರತ್ನ ಜಂಭಾರಿದಂಭೋಳಿಭಾರಂ ಘನದಂತ ನಿರ್ಧೂತ ಕಾಲೋಗ್ರದಂತಂ ಪದಾಘಾತ ಭೀತಾಬ್ಧಿಭೂತಾದಿವಾಸಂ ರಣಕ್ಷೋಣಿದಕ್ಷಂ ಭಜೆ ಪಿಂಗಳಾಕ್ಷಂ. ಘನದ್ರತ್ನ ಜಂಭಾರಿದಂಭೋಳಿಭಾರಂ ಘನದಂತ ನಿರ್ಧೂತ ಕಾಲೋಗ್ರದಂತಂ ಪದಾಘಾತ ಭೀತಾಬ್ಧಿಭೂತಾದಿವಾಸಂ ರಣಕ್ಷೋಣಿದಕ್ಷಂ ಭಜೆ ಪಿಂಗಳಾಕ್ಷಂ. ಘನದ್ರತ್ನ ಜಂಭಾರಿದಂಭೋಳಿಭಾರಂ ಘನದಂತ ನಿರ್ಧೂತ ಕಾಲೋಗ್ರದಂತಂ ಪದಾಘಾತ ಭೀತಾಬ್ಧಿಭೂತಾದಿವಾಸಂ ರಣಕ್ಷೋಣಿದಕ್ಷಂ ಭಜೆ ಪಿಂಗಳಾಕ್ಷಂ.
घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गलाक्षम् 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 घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गलाक्षम्
घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गलाक्षम्
घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् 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 घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम्
घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम्
घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षम् भजे पिङ्गळाक्षम्
घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम्
घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम्
घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम् घनद्रत्नजम्भारिदम्भोळिभारम् घनधन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूतादिवासम् रणक्षोणिदक्षं भजे पिङ्गळाक्षम्